ஆனால் மேலே போயிட்டோமா நாம்? ஆன் பண்ணிடா அது பண்ணிட்டியா? சரி சரி ஓகே. శ్రీలక్ష్మీ రమణం నౌమి గౌరీ రమణరూపిణం స్ఫోటరూపం యతస్సర్వం జగదేతద్వివర్తతే. శ్రీగురుభ్యో నమః. భూషణసారः లకారార్థనిర్ణయः. అత్ర యత్ర తావత్ ఖండక్రియా ఏవ ధాత్వర్థः इति सः अनुच्छेदः. तस्मिन् अनुच्छेदे इत्यत्र वाकारः अनास्थायाम् इति पर्यन्तं पाठितम्. पूर्वलक्षणापेक्षया अस्य गुरुत्वात् भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन तद्ग्रहे भविष्यत्वग्रहे च तदवच्छिन्नत्वरूपवर्तमानत्वग्रहः इत्यन्योन्याश्रयाच्च पूर्वलक्षणापेक्षया अस्य लक्षणस्य गुरुत्वम्. इदानीं मूले किमस्ति? किं नाम वर्तमानत्वम् इति पृष्ठे प्रारब्धापरिसमाप्तत्वम् इति एकं लक्षणं, भूतभविष्यद्भिन्नत्वं वा लक्षणं. तत्र अयं व्याख्याकारः किम् अवदत्? वा द्वितीयलक्षणं तावत् अनास्थया प्रयुक्तं. द्वितीयलक्षणम् अनास्थया प्रयुक्तं. द्वितीयलक्षणे अनास्था विद्यते. द्वितीयलक्षणे अनास्था विद्यते इति कथं सूच्यते? वा इत्यनेन सूच्यते. वा इति तावत् अनास्थायाम् अर्थे इति उक्तं. तत् कथं त्वया उच्यते? व्याख्याकर्त्रा त्वया कथम् उच्यते वा इति अनास्थायां प्रयुक्तम् इति चेत् सः तत् समर्थयति. वा इति अनास्थायामेव प्रयुक्तम् इति स्वकथनं समर्थयति सः. किं कारणम् इत्युक्ते पूर्वलक्षणापेक्षया एतत् लक्षणं गुरु विद्यते इत्युक्ते गुरुत्वं विद्यते, गौरवं विद्यते. पूर्वलक्षणापेक्षया अस्य गुरुत्वात्. तदनन्तरं भविष्यत्वस्यापि पूर्वलक्षणापेक्षया अस्मिन् लक्षणे गौरवं विद्यते इति एकं कारणं. भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन, तर्हि पश्यतु, भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन तद्ग्रहे किं भवति? भविष्यत्कालः अपि वर्तमानकालः भवेत्. कथम्? ஏன் நானே பாஸ் பண்ண முடியாதா? तत्र भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन तद्ग्रहे इत्युक्ते एवं वक्तव्यं. भूतभिन्नत्वं भविष्यद्भिन्नत्वं वर्तमानत्वम् इति वक्तव्यम्. अत्र मूले तावत् भूतभविष्यद्भिन्नत्वम् इति सहैव विद्यते. भूतभिन्नः वर्तमानः, भविष्यद्भिन्नः वर्तमानः इत्येवं स्वीकृते. भूतभिन्नः वर्तमानः इति कथनपक्षे भूतभिन्नत्वं वर्तमाने अपि विद्यते, भविष्यति अपि विद्यते इति कारणात् किं भवति? भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन, एवञ्च भविष्यत्कालेपि वर्तमानत्वलक्षणम् अतिव्याप्तं स्यात्. वर्तमानत्वस्य किं लक्षणं? भूतभिन्नत्वम् इति स्वीकर्तव्यं. तर्हि भूतभिन्नत्वं कुत्र विद्यते? भविष्यति विद्यते. भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन अथवा एवं भवतु एतदपि त्यज्यताम्. अहं कञ्चित् प्रकारमाश्रित्य प्रतिपादयितुम् अहं प्रवृत्तः. अथवा एवं भवतु, इदानीं वर्तमानत्वस्य किं लक्षणम् इति पृष्टे भूतभविष्यद्भिन्नत्वम् इति वदसि.
तर्हि भविष्यल्लक्षणं किम् इति पृष्टे भूतवर्तमानभिन्नत्वं भविष्यत्वम् इति वदेः। तर्हि किं भवति, वर्तमानत्वज्ञानं तावत् भविष्यज्ञानापेक्षं विद्यते। भविष्यज्ञानं वर्तमानज्ञानापेक्षं भवेत्। अवगतं वा? एवञ्च अन्योन्याश्रयः भवेत्। एवं भूतभविष्यद्भिन्नत्वं वर्तमानत्वम् इति यथा उच्यते तद्वत् किं नाम भविष्यत्वम् इति पृष्टे भूतवर्तमानत्वभिन्नं भविष्यत्वं। तर्हि भविष्यत्वं ज्ञात्वा एव वर्तमानत्वज्ञाने भविष्यत्वग्रहः कारणं भवति। भविष्यत्वग्रहस्य अपेक्षा विद्यते। भविष्यत्वग्रहे वर्तमानत्वग्रहस्य अपेक्षा विद्यते इति स्यात्। तथा किञ्चित् अस्माभिः स्वीकर्तव्यम्। भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन तद्ग्रहे वर्तमानत्वग्रहे, ग्रहः नाम ज्ञानं, वर्तमानत्वज्ञाने भविष्यत्वग्रहे च तदवच्छिन्नत्वरूपवर्तमानत्वग्रहः, तदवच्छिन्नत्वरूप इत्युक्ते भविष्यत्वावच्छिन्नत्वरूपवर्तमानत्वग्रहः। भविष्यत्वावच्छिन्नत्वं केन प्रकारेण इति पृष्टे भविष्यद्भिन्नत्वम् इति वक्तव्यं। तदेव किल भूतभविष्यद्भिन्नत्वम् इति कथनवत् भूतवर्तमानत्वभिन्नत्वम् इति वक्तव्यं। तर्हि एवं च तस्मिन् ज्ञाने इत्युक्ते भविष्यत्वविषयकज्ञाने भूतत्वज्ञानस्यापि अपेक्षा विद्यते। वर्तमानत्व अपेक्षा विद्यते। पूर्वलक्षणापेक्षया अस्य गुरुत्वात् भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन भविष्यत्वं कथं विद्यते, वर्तमानत्वघटितं विद्यते। भविष्यत्वं वर्तमानत्वघटितं विद्यते इत्युक्ते सर्वमपि पश्यतु तत्र भविष्यत्वं वर्तमानत्वघटितं न स्यात्, भविष्यत्वग्रहः विद्यते किल, भविष्यत्वज्ञानं। तादृशज्ञानं प्रति किं वर्तमानत्वज्ञानं तावत् कारणं स्यात् इति तात्पर्यं। वस्तुतः सः पदार्थः एतत् पदार्थेन घटितः न भवेत्, तत् पदार्थविषयकज्ञानं प्रति कारणं भवेत्। तदेव एवम् उच्यते। अवगतं वा? भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन, वस्तुतः साक्षात् भविष्यत्वं वर्तमानत्वघटितं न स्यात्, तद्ग्रहे इति। एवञ्च तद्ग्रहशब्दः तत्र एवं वक्तव्यं, भविष्यत्वस्यापि इत्युक्ते भविष्यत्वग्रहस्यापि वर्तमानत्वघटितत्वेन, वर्तमानत्वग्रहघटितत्वेन, वर्तमानत्वज्ञानघटितत्वेन। अवगतं वा? ज्ञानघटितत्वं नाम पदार्थः ज्ञानघटितः कदापि न भवति। तादृशज्ञानविषयकत्वं कुत्र स्यात्? तस्मिन् पदार्थे। एवञ्च इत्युक्ते भविष्यत्वज्ञानविषयकत्वं यदि वर्तमानत्वे स्यात् तदानीमेव तत् किमिति भवति, घटितम् इति उच्यते। साक्षात् घटितत्वं यथा वा इतरपदार्थयोः घटितत्वं जातिव्यक्त्योः घटितत्वं भवति, गुणगुणिनोः, तद्वत् अनयोः पदार्थयोः घटितत्वं न भवति। அதில் ஞானத்தை கொண்டு வந்து முடிச்சிடணும். சரியா? நிறைய இடங்கள் இப்படி தான் நிர்வாகம் பண்ணுவா. भविष्यत्वस्यापि वर्तमानत्वघटितत्वेन तद्ग्रहे कमा भविष्यत्वग्रहे च अंग सरियायिट्टार अंग ग्रहशब्दं पोट्टार भविष्यत्वग्रहे च भविष्यत्वज्ञाने च तदवच्छिन्नत्वरूपवर्तमानत्वग्रहः इत्युक्ते भविष्यत्वावच्छिन्नवर्तमानत्वग्रहः புரியுதானுங்க அதுவும் எப்படி தெரியுமா भविष्यत्वज्ञानं प्रति वर्तमानत्वज्ञानं कारणम् इत्युक्ते तच्च वर्तमानत्वं किं रूपम् इति पृष्टे भविष्यत्वघटितवर्तमानत्वज्ञाने भविष्यत्वघटितवर्तमानत्वज्ञाने सत्येव भविष्यत्वज्ञानं भवति इति
அதுதான் விஷயம். இதனுடைய பிரகார ஜானார்த்தம் தத்ர பவிஷ்யத்வ ஜானார்த்தம் வர்த்தமானத்வ ஜானம் அபேட்சிதம் வித்யதே. தச்ச வர்த்தமானத்வம் கீதृशं स्यात् यद् विषयक ज्ञानम् इदानीम् अपेक्षितं. किं विषयक ज्ञानं? भविष्यत्व तदेव ज्ञानं कारणीभूतज्ञानस्य प्रकारः स्यात्. कारणीभूतज्ञानं किं? वर्तमानज्ञानं. तच्च वर्तमानत्वं कथं स्यात् इत्युक्ते भविष्यत्वग्रहविशिष्टं स्यात्. भविष्यत्वग्रहे च तदवच्छिन्नरूप. तदवच्छिन्न इत्युक्ते भविष्यत्वग्रहावच्छिन्नत्वरूप वर्तमानत्वग्रहः. अवगतं वा? इति अन्योन्याश्रयाच्च भवतु. गुरुत्वं केन प्रकारेण तत्र न निरूपितं. तदपेक्षया गुरु इति अथवा गुरुत्वं केन प्रकारेण इत्युक्ते एवं वक्तुम् अहमेव वदामि. ग्रन्थे अन्यत्र कुत्रापि स्यात्. स्वविषयकज्ञानार्थं स्वेतरपदार्थद्वयविषयकज्ञानम् अपेक्ष्यते इति गुरुत्वं. स्वविषयकज्ञानार्थम् इत्युक्ते वर्तमानत्वविषयकज्ञानं प्रति स्वेतर वर्तमानापेक्षया भिन्न स्वेतर पदार्थद्वयविषयकज्ञानं. पदार्थद्वयं न भूतम् ஒரு பதார்த்தம். அது தேன அனேன பிரகாரேன குருத்துவம்னு சொல்லிக்கலாம். சரியா? சொல்லணும்டா, வேறு வழி இல்லைடா. இல்லை வேறு ஏதாவது சொன்னால் ஏற்றுக்கணும். एवं भूतत्वमादायाप्यन्योन्याश्रयः द्रष्टव्यः. करेक्ट, நான் சொன்னதான் ரைட்டு. இப்போ பார்த்துருக்கேன் வந்து. அப்போ என்ன பண்ணார்னா, லக்ஷணகதனே भूतभविष्यत् भिन्नत्वं वर्तमानत्वम् इति यद्यपि उच्यते तथापि भूतभिन्नत्वं वर्तमानत्वं சொல்லு भविष्यत् भिन्नत्वं वर्तमानत्वं. तत्र भूतभिन्नत्वे सति भविष्यत् भिन्नत्वं वर्तमानत्वम् அப்படி சொல்லிக்கணும். भूतभिन्नत्वे सति भविष्यत् भिन्नत्वं वर्तमानत्वं भविष्यत् भिन्नत्वे सति भूत भिन्नत्वं वर्तमानत्वं எப்படி சொன்னாலும் तस्मिन् अंशे प्रथमदलेपि अन्योन्याश्रयः भवति, द्वितीयदलविषयेपि अन्योन्याश्रयः भवति. अन्योन्याश्रयात् उभयोः पदार्थयोः सिद्धिः न भवति. तत्र अन्योन्याश्रयः सर्वत्र दोषाय न भवति. अन्योन्याश्रयः इदानीं यदा तावत् सिद्धये पदार्थसिद्धये अन्योन्याश्रयः भवति तदानीमेव दोषः. ஒரு பதார்த்தம் வந்து சித்திக்கிறதுக்கே பரஸ்பர அபேட்சா இருக்குன்னும் போது தான் தோஷம். पदार्थ सिद्ध्यनन्तरं यदि अन्योन्याश्रयः तर्हि दोषः न भवति. इदानीं तावत् यागं कुर्वन्ति, यागेन वृष्टिः भवति, वृष्ट्या तावत् यागः चलति. तत्र पश्यतु, यागसिद्ध्यर्थं वृष्टिः अत्यन्तम् अपेक्षा. वृष्ट्यनन्तरमेव यागः. यदि वृष्टिः नास्ति तर्हि यागः नैव भवेत् इति न. केनापि प्रकारेण यागः सिद्ध्यति. यागसिद्ध्यनन्तरमेव वृष्टिः सदा. यागं विना वृष्टिः कदापि न भवति इति न. केनापि प्रकारेण वृष्टिः भविष्यति. तदनन्तरं यागमपि निमित्तीकृत्य या वृष्टिः तत्प्राप्तये तावत् यागः कर्तव्यः. पुरिञ्जदा? यत्र तावत् उभयोः पदार्थयोः स्वस्वसिद्ध्यर्थमेव परस्पराश्रयः विद्यते तत्र एव अन्योन्याश्रयः दोषाय भवति. अतः नागेश एकम् उदाहरणं प्रदर्श्य स्पष्टीकरोति महाभाष्यकारः. तत्र जले नौः न चलति, स्थले जले एव नौः चलति, स्थले तावत् न चलति. स्थले नौः न चलति, स्थले शकटं चलति, परन्तु जले न चलति. परन्तु अन्योन्याश्रयेण उभयं सिद्ध्यति इति सः वदति. किं? स्थले शकटस्य उपरि नावं गृहीत्वा सः चलति, जले नावि शकटं निक्षिप्य सः तरति. तत्र अन्योन्याश्रयः कथं सिद्ध्यति इति सः पृच्छति. तदानीं सः वदति स्थलभेदः विद्यते इति वदति. कुत्रचित् कालभेदः, कुत्रचित् स्थलभेदः. यत्र तावत् युगपत् अस्मिन् क्षणे यदि मम सिद्धिः अपेक्षते तर्हि त्वदुपकारः आवश्यकः. अस्मिन् क्षणे तव सिद्धये मम उपकारः आवश्यकः. तादृशस्थले एव अन्योन्यं. புரிஞ்சுதா? ஸ்தலபேதமோ காலபேதமோ வந்ததுன்னா பிரச்சனை இல்லை. அப்படி இல்லாமல் சித்தி இதான் அன்யோன்யாசிரியம் எப்போ பார்த்தாலும் தோஷமாக வரா. ஞாபகம் வச்சுக்கோ.
ननु सत्ताश्रयत्वादीनां धात्वर्थे तत्र असङ्गतिः तेषाम् अखण्डत्वेन अवयवघटितोक्तलक्षणवर्तमानत्वासम्भवादत आत्मास्तीति। इदानीं सत्ताश्रयत्वादीनां धात्वर्थे सत्तायाः आश्रयः सत्ताश्रयत्वं तदेव किं धात्वर्थः इत्युक्ते सत्ता इति अयं पदार्थः कुत्रचित् फलत्वेन उच्यते, कुत्रचित् व्यापारत्वेन निर्दिश्यते। वयं किं वदामः, अस्धातोः अर्थः कः इति पृष्टे सत्तानुकूलव्यापारः इति वदन्ति। तर्हि सत्ता नाम फलस्थाने अस्ति इति, परन्तु तत्र एतादृशस्थलेषु अकर्मकधातवः एते, तत्र तावत् फलं तद्वत् व्यापारम् एतद् उभयोः समानाधिकरण्यम्। अतः विविच्य ज्ञातुं न शक्नुमः। व्यवहर्तुं किञ्चित् पठित्वा व्यवहर्तुं शक्नुमः। सामान्यतया यथा वा विकृतिः अन्या अधिश्रयणादिकम् अन्यत् इति तद् तथा न भवति। एवञ्च सत्ताश्रयत्वादीनां धात्वर्थे तत्र असङ्गतिः। किं कारणं, तेषाम् अखण्डत्वेन सत्ताश्रयत्वं किं रूपं विद्यते, अखण्डरूपं विद्यते। इत्युक्ते पर्वते सत्ता अस्ति, तदनुकूलव्यापारः कुत्र अस्ति, तदनुकूलव्यापारस्य आश्रयः कः, पर्वतः। स च पर्वतः कल्पकालादारभ्य प्रलयकालपर्यन्तं नित्यः विद्यते। एवञ्च सत्ताश्रयत्वं तावत् सत्तानुकूलव्यापाराश्रयत्वं कुत्र विद्यते, पर्वते तावत् अखण्डतया विद्यते। यदि तावत् व्यापारे यदि समूहः व्यापारः मध्ये अखण्डव्यापाराः अवान्तरव्यापाराः अवयवत्वेन भवेयुः, तदानीमेव प्रथम अवयवव्यापारम् आधारीकृत्य वयं तावत् शब्दप्रयोगाधिकरणं प्रथम अवयव इत्येवम् आद्यवयव इति वदामः। आद्यवयवः एव नास्ति, यतः यः व्यापारः सः अखण्डः अनुस्यूतः विद्यते। वस्तुतः पश्यतु, एकः एव व्यापारः विद्यते, अनेके व्यापाराः न सन्ति, अवान्तरव्यापाराः अपि न सन्ति। प्रथमक्षणे एकः व्यापारः, प्रथमक्षणे सत्तानुकूलव्यापारः अन्यः। पश्यतु, पर्वते प्रथमक्षणे सत्तानुकूलव्यापारः अन्यः, तस्मिन्नेव पर्वते द्वितीयक्षणे सत्तानुकूलव्यापारः अन्यः इति वयं न अङ्गीकुर्मः। एका एव सत्ता पर्वते, तादृशसत्तानुकूलव्यापारः एकः एव, अखण्डः कोऽपि नास्ति। तर्हि प्रथमक्षणे इति कथं वा सङ्गच्छति इति पृच्छति। अवगतं वा? तेषाम् अखण्डत्वेन अवयवघटितोक्तलक्षण अवयवघटितपदार्थस्य यत् लक्षणं कुत्र पचति इत्यत्र पाकः कथमस्ति, अवयवघटितः विद्यते। अवयवघटितपदार्थविषये एव अवयवविषयकलक्षणं भवति। अवयवघटित उक्तलक्षणवर्तमानत्व असम्भवः। अत आह असम्भवात् हेतोः अतः तादृश असम्भवरूपस्य हेतोः निवारणाय आह वदति। அதன்ற அர்த்தம் அதனால் சொல்கிறார், அதனால்னா ஏன் சொல்லுவானே, அது அந்த சம்சயம் போகணுன்றதுக்காக சொல்கிறார்னு வியாக்கியானம். அதனால்ன்ற சப்தத்துக்கு புரியுதா? ஆத்மாஸ்தீதி அனித்யத்வாதிதி किमस्ति, आत्मास्तीति पर्वताः सन्ति इत्यादौ तत्तत्कालिकानां राज्ञां क्रियायाः अनित्यत्वात् तत्तद्विशिष्टस्य उत्पत्त्यादिकमादाय वर्तमानत्वम् ऊह्यम् उक्तं। मूलं पाठितं किल मया भवतु। तत्र अनित्यत्वादिति क्रियायाः अनित्यत्वात् सावयवत्वेन प्रागभावप्रतियोगित्वे सति ध्वंसप्रतियोगित्वात् इत्यर्थः। ध्वंसाप्रतियोगिन सावयव प्रागभावप्रतियोगित्वे सति ध्वंसप्रतियोगित्वं प्रथमं तावत् व्यावृत्तिस्थले एव किं तत्र अतिव्याप्तिवारणस्थले एव प्रागभाव अप्रतियोगित्वम् इति दलं प्रयुक्तं। तद्वत् ध्वंस अप्रतियोगित्वम् इदानीं तावत् लक्षणे तत् इष्टं प्रागभावप्रतियोगित्वं। तर्हि अस्माभिः किं कर्तव्यं, प्रथमलक्षणपरिष्कारसमये इदं दलम् अस्माभिः योजनीयम्. இங்கே நீங்கள் தான் பண்ணணும். அதை குत्रापि वार्ता किं वाक्यार्थनिरूपणसमये तत्र शब्दप्रयोगाधिकरणवृत्ति இல்லையா, कालत्वव्याप्य धर्मत्वेनोपलक्षित तत्तत्कालावच्छिन्नत्वे सति प्रागभावप्रतियोगित्वे सति
இல்லையா? துவம்ச பிரதியோகித்வம்னு சேர்த்துக்கும். அந்த தளத்தை அங்கே சேர்த்துனா சரியா? அது இங்கே வந்திருக்காரு, இதை நீங்கள் சேர்த்து பாருங்க ஒரு தடவை. இது நாம சொல்லி பார்த்தோம்டா. अप्रतियोगित्वं नाम என்ன சொன்னோம்னா यदि अप्रतियोगित्वं नववादने विद्यते, यदि अप्रतियोगित्वमेव विद्यते तर्हि किं भवति? नववादनात् पूर्वतनकालस्य वर्तमानत्वं नैव सिद्ध्यति. अप्रतियोगित्वं தான போட்ட நீனு. ஆனால் என்ன ஆயிடுது? பிரதியோகித்துவம் வரணும். ஸ்வவிருத்தினா இது நவவாதனாத் பூர்வகால விருத்தி, ஸ்வகால பூர்வகால விருத்தி கிம் பவதி? அப்பிரதியோகித்துவம் தானே வரும். பிரதியோகித்துவம் வருமா? நவவாதனே பிரதியோகித்துவம் வருது. பூதகாலस्य பிரதியோகம். இப்போ சாவயவத்வேன கிம் அஸ்தி? அனித்யத்வாத். குத்திர அனித்யம்? ராஜ்ஞாं क्रियायाः राजनि काचन क्रिया विद्यते. राजा गच्छति अथवा राजा पचति इत्येव भवतु. राजा पचति इत्युक्ते तत्र किम् अनेके अवयवाः सन्ति. एवञ्च सावयवत्वेन अनेक अवयवेषु सत्सु एव समूहे यदि अनेके अवयवाः भवेयुः तदानीं किं भवति? प्रागभावप्रतियोगित्वं सम्भवति. प्रागभाव प्रतियोगित्वं सम्भवति. कुत्र इत्युक्ते कुत्र? नववादनकाले नववादन वदतु एकवारं. प्रागभावप्रतियोगित्वे सति ध्वंसाप्रतियोगित्वं स्यात्. ध्वंसाप्रतियोगित्वं कुत्र स्यात् इत्युक्ते सर्वत्र स्यात्. सर्वत्र एतादृश अवयवविशिष्टकालेषु एतत् स्यात्. एकं आदाय वदतु. प्रागभाव प्रतियोगी भवति एकनिमेषः नववादनकालः एव प्रागभाव प्रतियोगिता तत्र विद्यते नववादनकाले. ध्वंसप्रतियोगित्वमपि विद्यते. एवम् अस्माभिः वक्तव्यं. वर्तमानकालत्वेन यः पदार्थः अत्र स्वीकृतः तत्र तस्मिन् पदार्थे किं स्यात्? प्रागभावप्रतियोगित्वं स्यात्, ध्वंस प्रतियोगित्वमपि स्यात्. तदुभयं भवति. तत्र सर्वत्र प्रागभावः इत्युक्ते स्वप्रागभावप्रतियोगित्वम् इति. स्व इति तावत् वर्तमानकालः. वर्तमानकालत्वेन विवक्षितः पदार्थः कः इत्युक्ते नववादनात् दशवादनपर्यन्तं स्वीक्रियतां तदेव. तस्मिन् पदार्थे वर्तमानत्वं विद्यते. तस्मिन् पदार्थे यदि वर्तमानत्वं साधनीयं, वर्तमानत्वं विद्यते इति न वक्तव्यं. तस्मिन् पदार्थे यदि वर्तमानत्वं साध्यते तर्हि प्रागभावप्रतियोगित्वं तत्र स्यात्, विद्यते. दशवादनानन्तरं यः ध्वंसः तद्ध्वंसप्रतियोगित्वमपि स्यात्, विद्यते एव. एवञ्च अक्षरसङ्ग्रहः. अत एव सावयवत्वं यत्र विद्यते तत्र एव एतत् सम्भवति कारणादेव. एक एव विद्यते. तर्हि किं भवति? तत्र प्रागभावः वर्तमानकाले इत्युक्ते यदा शब्दः प्रयुज्यते तत्र शब्दप्रयोगः अपि स्वीकर्तव्यः. शब्दप्रयोग अधिकरणत्वं विद्यते. शब्दप्रयोगाधिकरणत्वेन यः कालः सम्मतः तत्कालप्रागभावप्रतियोगित्वं तस्मिन् काले प्रागभावप्रतियोगित्वं विद्यते इति वक्तुं न शक्नुमः. यदि किं कारणम् इत्युक्ते कल्पकालादारभ्य एव आरब्धः किल. शब्दप्रयोगापेक्षया शब्दप्रयोगः यस्मिन् काले तदेव. नववादनादारभ्यते दशवादने तस्य समाप्तिः. तर्हि तस्य प्रागभावे वक्तुं शक्यते, प्रध्वंसाभावे वक्तुं शक्यते. पर्वताः सन्ति इत्यत्र नित्यत्वात् सत्यं नित्यत्वम् इति मया तावत् सृष्टेः आरभ्य प्रलयपर्यन्तम् इति उक्तं. तादृशशब्दे प्रयुक्ते सृष्टेः प्राक् यः प्रागभावः तादृशप्रागभावप्रतियोगित्वम् अत्र विद्यते किल इति संशयः स्यात्. अतः तादृशप्रश्नस्य अनुत्थापनाय एवं वदन्तु नित्यपदार्थः इति वदन्तु. आत्मा अस्ति. அது வச்சுக்கோப்பா சரியா? அது இன்னும் கொஞ்சம் நல்லாயிருக்கும்.
तद्विशिष्टस्य अनित्यराजक्रियादिविशिष्ट सत्तादिरूपार्थस्य अवगतं वा तद्विशिष्टस्य इति मूले विद्यते किल तद्विशिष्टस्य इत्युक्ते अनित्यराजनिष्ठ न अनित्यराजक्रियानिष्ठ राजा नित्यः वा भवतु राजनिष्ठक्रिया तावत् राजानित्यः न भवति केवलं तत्र अस्माकं विवक्षा नास्ति राजनिष्ठक्रिया एव राजनिष्ठक्रियायाः कीदृशी अस्ति अनित्यभूता विद्यते தற்சப்தத்தினால விவரணம் பண்ணுறாரா தத்துன்னு சப்தம் வந்து சாமான்யமாக இருக்குது அதுக்கு வந்து அனித்தியன்ற ஒரு விவரணம் பண்ணுறாரு அவர் தத் விசிஷ்ட ராஜனிஷ்ட அனித்யக்ரியா விசிஷ்ட ராஜனிஷ்ட அனித்யக்ரியா விசிஷ்ட அப்படின்னு விசிஷ்ட சத்தாதி ரூபஸ்ய அர்த்தஸ்ய இப்போ சத்தாவை என்னவா யூஸ் பண்ணுறாரு வியாபாரமாக யூஸ் பண்ணுறாரு சத்தாதி ரூபார்த்தஸ்ய இல்லையா சத்தாதி ரூப வியாபாரஸ்ய அப்படின்னு அர்த்தம் ஆனால் இங்கே கூட இவ்வளோ நேரம் தத்திர व्याख्याने तावत् कालपरतया एव विवरणं कृतं सत्तादिरूपार्थः व्यापाररूपः तर्हि क्रिया एव तर्हि यद्यपि उक्तं तथापि एतादृशलक्षणसमन्वयकाले कालपर्यन्तम् अस्माभिः गन्तव्यम् அப்படின்னு கொண்டு வந்துடணும் எல்லாம் ஞாபகம் வச்சுக்கோங்க तथा च केवलसत्तादिरूपार्थे तदसत्वेपि उक्तविशेषणविशिष्टे तस्मिन् विशेषणांशमादाय तत्सत्वं नानुपपन्नम् इति भावः अनुपपन्नं न तर्हि उपपन्नमेव इति भावः केवलसत्तादिरूपार्थे यदा तावत् सत्ता एव अर्थः इत्युक्ते सत्तानुकूलव्यापारः इत्येव वक्तव्यं वस्तुतः परन्तु केवलव्यापारः इति यदि उच्यते अथवा एवं भवतु केवलसत्तादिरूपार्थे इत्युक्ते अवान्तरव्यापाराः यदि स्वीक्रियन्ते तदानीमेव अवान्तरव्यापाराः भिन्नभिन्नाः भवेयुः प्रथमम् अधिश्रयणम् अधश्रयणं घट्टनं ताडनं चालनम् इत्येवं पृथक् पृथक् सत्तादिरूपार्थः एक एव तथा च केवलसत्तादिरूपार्थे तदसत्त्वेपि इत्युक्ते सत्तादिरूपार्थ असत्त्वेपि उक्तविशेषणविशिष्टे तस्मिन् विशेषणांशमादाय तत्सत्त्वं नानुपपन्नम् उपपद्यते एव என்ன சொல்ல வராரு அப்படின்னா நான் சொல்கிறேன் ததசத்வேபி அப்படின்னா இங்கே என்ன பண்ணுறாருன்னா अस्माभिः विवरणवेलायां तादृशखण्डव्यापारविशिष्टसमूहव्यापारः इति उच्यते किल इदानीं तावत् पूर्वं सर्वं सामान्यतया वदामः प्रथमं नववादनमेव कथं भवति शब्दप्रयोगाधिकरणं भवति स एव किं भवति तत्र समूहव्यापारस्य आद्यवयवः भवति तादृश आद्यवयवविशिष्टत्वेन कश्चन समूहः विद्यते एवञ्च आद्यवयविषये केचन विशेषणानि दत्तानि सत्ताविषये तावत् विशेष्यं सत्ता इति तत् निरूपितम् एतत् सर्वं कुत्र न सम्भवति सत्ता आत्मा अस्ति पर्वताः सन्ति इत्यत्र एतत् सर्वं भवति एवं नैव भवति एवञ्च लक्षणं तावत् तत्र नान्वेति यद्यपि लक्षणं न अन्वेति उक्तलक्षणं तावत् कदा अन्वेति इत्युक्ते अवयवाः अपि भवेयुः अवयवी अपि भवेत् तदानीमेव लक्षणे विद्यमानविशेषणांशस्य सिद्धिः अवयवेषु सत्सु एव विशेषणांशस्य सिद्धिः अवयविनि सत्येव विशेष्यांशस्य सिद्धिः दलद्वयस्य परन्तु यदा एका एव सत्ता धात्वर्थः तदानीं तावत् एतत् न सिद्ध्यति तथापि विशेषणांशमादाय किं विशेषणम् इत्युक्ते यद्यपि पर्वतनिष्ठ सत्ता एवं नास्ति तथापि राजनिष्ठ सत्ता विद्यते किल राजनिष्ठ क्रिया विद्यते किल तत्र किम् अस्ति एकः व्यापारः पाकव्यापारः तस्मिन् व्यापारे किम् अस्ति आद्यवयवः विद्यते तादृश आद्यवयवविशिष्टत्वं कस्य विद्यते इत्युक्ते सत्ताव्यापारस्य विद्यते तादृश आद्यवयवविशिष्टत्वं यद्यपि
सम्पूर्णपाकक्रियायाम् अस्ति तथापि तद्विशिष्टत्वं कस्य अस्ति सत्तायाः विद्यते इति कारणात् यद्यपि विशेष्ये वयं किं वदामः राजसत्ता अथवा राजनिष्ठक्रियाविशेषविशिष्टा सत्ता राजनिष्ठक्रियाविशेषविशिष्टा सत्ता इति वदामः तत्र सत्तायां यद्यपि इदं लक्षणं नान्वेति तथापि विशेषणांशः कः राजनिष्ठक्रियाविशेषः तत्र तावत् अयम् अंशः इत्युक्ते लक्षणं तावत् अन्वेति इति कृत्वा वर्तमानत्वं कुत्र विशेष्येपि विशेष्यमित्युक्ते किं पर्वतनिष्ठसत्तायामपि वर्तमानत्वं सङ्गच्छते अवगतं वा तथा च पुनः केवलसत्तादिरूपार्थे तदसत्त्वेपि इत्युक्ते लक्षणासत्त्वेपि उक्तविशेषणविशिष्टे तस्मिन् उक्तविशेषणविशिष्टम् उक्तविशेषणं नाम किम् एतत् लक्षणविशेषणमपि न राजनिष्ठ तद्विशिष्टत्वम् इति उक्तं किल राज्ञां क्रियायाः अनित्यत्वात् तद्विशिष्ट नाम राजनिष्ठ अनित्यक्रियाविशिष्ट उत्पत्त्यादिकं पुरिदा अपन्त्र विशेष्यं किं तत्र सत्ता एव विशेष्यं विशेषणं किं राजनिष्ठ अनित्यक्रियाविशेष विशिष्ट उत्पत्त्यादिकम् आदाय विशेष्यस्य इत्युक्ते सत्तारूपस्य पदार्थस्य सत्तारूपे पदे किं स्वीक्रियते वर्तमानत्वं स्वीक्रियते तदसत्त्वेपि उक्तविशेषणविशिष्टे तस्मिन् विशेषणांशमादाय न तु विशेष्यांशमादाय विशेषणांशे एव एतत् लक्षणं सम्यक् घटते या आरोपितः यः पदार्थः या तस्मिन्नेव पदार्थे एतत् लक्षणं सङ्गच्छते यस्मिन् आरोपः कृतः तत्र न सङ्गच्छते एल्लाम विशेषणमादाय लोकव्यवहारः उपाधिमादाय व्यवहारः अनि एप्पडी अद्वैतशास्त्रे उच्यते अनेके व्यवहाराः सन्ति एते सर्वेपि व्यवहाराः किम् आधारित उपाधिमादाय तद्वत् विशेषणमादाय अयं व्यवहारः तत्सत्त्वं नानुपपन्नम् उपपद्यते एव परन्तु विशेष्यांशमादाय यदि व्यवहारः तर्हि नोपपद्यते इत्यर्थः यद्वा तद्विशिष्टेत्यस्य यदा अव्यवहितत्वात् अनित्यत्वस्यापि परामर्शात् तादृशक्रियागतं वर्तमानत्वम् आरोप्य सत्ताद्यर्थकः लडित्यर्थः तत्र स्वोत्प्रेक्षितत्वं निरस्यति उक्तं हि तिष्ठतेः अधिकरणम् इति सरिया इदानीं तावत् किं इह भूतभविष्यद्वर्तमानानां राज्ञां क्रियाः तिष्ठतेः अधिकरणं पर्वतः तिष्ठति इत्यत्र अनन्तरं पश्यामः वा